कर्तुं गृहे त्वं स्वयं दुर्वा पद्मपवित्रसरसपय श्रीखण्डपुष्पाक्षतये युक्तं काञ्चनभाजनस्तमुदकं व्याघ्रं गृहाणात् प्रभो। ओम अवतारिणे स्वामिनारायण नमो हस्तयोर्घ्यं समर्पयामि। आचमनीयं मुखावर તમારે ચમચી ચોખ્ખા પાણીથી ધરાવજો। ततो विराजायत विराजो यदि पुरुषः सजातो यत्यदिच्छत पश्चात् भूमिमथो पुरः जीवान्त्यन्तिकमोक्षमीश कृपया कर्तुं भुवि त्वं हरे प्रादुर्भूय जनेषु सत्सु सदयश्चैकान्तधर्मं ददत्। आचमनीयं न प्रभो पयोदधि घृतं चैव मधु च शर्करायुतं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम्। ओम अवतारिणे श्री स्वामिनारायणाय नमो नमः। मिलित पंचामृत स्नानं समर्पयामि। बोलो सहजानंद स्वामी महाराज हरे कृष्ण महाराज की जय। હવે દૂધથી આપણે સ્નાન કરાવીએ છીએ। શુદ્ધોદક સ્નાન કરાવવાનું છે। પંચામૃત સ્નાનાંતે શુદ્ધોદક સ્નાનમ શુદ્ધોદક સ્નાનાંતે પંચામૃત સ્નાનમ સ્પય સ્નાનમ સમર્પયામિ। હવે દૂધથી સ્નાન કરાવવાનું। પય સ્નાનમ ओम पयः पृथिव्यां पयं औषधीषु पयो दिव्यन्तरिक्षे पयोदाः पयसवतिः प्रदिशः सन्तु मयम् अपायस्य समेतु ते विश्वतः सोम विष्णुम् भवादस्य सद्रदीक्षिरेण स्नपयामि। ओंकारात् प्रणमायोगसितार्षत् ओम जुष्टं गृह्णामेष देयो निरिन्द्राय